श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं त्रयोविंशः सर्गः। रामो दुरुत्पातान् लक्ष्मणाय कथयति। निमित्तानि निमित्तज्ञो दृष्ट्वा लक्ष्मणपूर्वजः सौमित्रीं सम्परिष्वज्य इदं वचनमब्रवीत्। परिगृह्योदकं शीतं वनानि फलवन्ति च बलौघं संविभज्येयं व्यूहातिष्ठेम लक्ष्मण लोकक्षयकरं भीमं भयं पश्याम्युपस्थितं प्रबर्हणं प्रवीराणां वृक्षा वानर रक्षसां वाताश कलुषाद्वान्ति कंपते च वसुन्धरा पर्वताग्राणि वेपन्ते पतन्ति च महीरुहाः मेघाक्रव्याद सङ्काशा परुषस्वनाः क्रूरा क्रूरं प्रवशन्ति मिश्रं शोणित बिन्दुभिः रक्तचन्दन सङ्काशा सन्ध्या परम दारुणां ज्वलतः प्रपत एतद् आदित्यादाग्निमण्डलम् दीना दीनस्वरा क्रूरा सर्वतो मृगपक्षिणः प्रत्यादित्यं विनर्दन् जनयन्तो महद्भयं रजन्यामप्रकाशस्तु संतापयति चंद्रमाः कृष्णरक्तांशुपर्यन्तो लोकक्षय इवोदितः ह्रस्वो रुक्षो अप्रशस्तश्च परिवेशस्तु लोहितः आदित्ये विमले नीलं लक्ष्मण दृश्यते रजसा महता चापि नक्षत्राणि हतानि च युगान्तमिव लोकानां पश्य शंसन्ति लक्ष्मण काकाशे नास्ततानि च गृध्रा परिपतन्ति च शिवाश्चाप्यशुभान् नादान् नदन्ति सुमहाभयान् शैलैश शूलैश खड्गैश विमुक्तैकपि राक्षसैः भविष्यत्यावृता भूमिम् अस्मिन् शोणित कर्दमां क्षिप्रमद्यैव दुर्दशां पुरीं रावणपालिताम् अभियाम जवेनैव सर्वैरर्हारिभिरावृताः इत्येवमुक्त्वा धन्वी स रामसङ्काम दर्शिनः अदर्शनः रामसङ्ग्रहमदर्शनः प्रतस्ते पुरतो रामो लङ्कामभिमुखे विभुः विभीषण सुग्रीवा सर्वे ते वानरशभाः प्रतस्थिरे विनर्दन्तो धृतानां द्विषतां वधे राघवस्य प्रियार्थं तु सुतरां वीर्यशालिनां हरीणां कर्मचेष्टाभिस्तुतोष रघुनन्दनः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्रयोविंशः सर्गः।